नमो नमः। अद्य वयम् अष्टमी कक्षायाः पुस्तके पञ्चमः पाठः कण्टके नैव कण्टकम् इति पाठस्य तृतीयं भागं पठामः। अस्य पाठस्य प्रथम-द्वितीये भागे अस्माभिः पठितं यत् कश्चन व्याघ्रः दौर्भाग्यात् व्याधस्य जाले बद्धः जातः। सः सहायं कर्तुं निवेदनं करोति। चञ्चलः तं जालात् बहिः निष्कासयति, परन्तु सः व्याघ्रः चञ्चलं खादितुम् इच्छति। चञ्चलः वदति यत् अहं तव सहायं कृतवान्, परन्तु तव माम् एव खादितुम् इच्छसि। तदा व्याघ्रः उक्तवान्, अरे मूर्ख, सर्वं स्वार्थं समीहते, कमपि पृच्छ इति। तदा चञ्चलः किं कृतवान् इति अस्मिन् भागे ज्ञास्यामः। अधुना इदं वाक्यं पश्यन्तु। चञ्चलः नदीजलम् अपृच्छत्। नदीजलम् अवदत्, एवमेव भवति, जनाः मयि स्नानं कुर्वन्ति, वस्त्राणि प्रक्षालयन्ति, तथा च मलमूत्रादिकं विसृज्य निवर्तन्ते, अतः सर्वं स्वार्थं समीहते। तात्पर्यं, चञ्चलः नदीजलम् अपृच्छत्, नदीजलम् अकथयत्, तथैव भवति। जनाः नदीजले स्नानं कुर्वन्ति, वस्त्राणां च प्रक्षालनं कुर्वन्ति, पुनः नद्याम् एव मलमूत्रादीनां विसर्जनम् अपि कुर्वन्ति। अतः सर्वे केवलं स्वमेव विषये चिन्तयति, सर्वे स्वार्थी सन्ति। हिंदी अर्थ। चंचल नदी जल से पूछता है। नदी जल कहती है, ऐसा ही होता है, लोग मुझ में स्नान करते हैं, कपड़ों को धोते हैं तथा गंदगी भी डाल देते हैं, इसलिए सभी स्वार्थी हैं। शब्दार्थ। नदी जलम अर्थात नद्या जलम अपृच्छत् अस्मिन् क्रियापदे पृच्छधातु लङ्लकार प्रथम पुरुष एकवचनम् अस्ति इत्युक्ते पृष्टवान्। एवमेव इति अव्ययपदमस्ति, अनेन प्रकारेणैव इत्यर्थः। भवति भूधातो लट्लकार प्रथम पुरुष एकवचनम् अस्ति। जना इत्यत्र जन इति अकारान्त पुल्लिंग प्रथमा विभक्ति बहुवचनम् अर्थात मनुष्याः। मयि इत्यत्र अस्मद् इति दकारान्त सर्वनाम शब्दः सप्तमी विभक्ति एकवचनम् अस्ति। स्नानम् इत्यत्र स्नान इति अकारान्त नपुंसकलिंग द्वितीया विभक्ति एकवचनम् अस्ति। कुर्वन्ति क्री धातु लट्लकार प्रथम पुरुष बहुवचनम्। प्रक्षालयन्ति प्र इति उपसर्ग शाल धातु लट्लकार प्रथम पुरुष बहुवचनम्। विसृज्य उपसर्ग ल्यप धातु। निवर्तन्ते नि उपसर्ग वृत्ति धातु लट्लकार प्रथम पुरुष एकवचन। प्रश्नाः सन्ति। कः अपृच्छत्? चञ्चलः अपृच्छत्। किम् अपृच्छत्? नदीजलम् अपृच्छत्। नदीजलं किम् अपृच्छत्? नदीजलं किम् अवदत्? नदीजलम् अवदत् सर्वं स्वार्थं समीहते। के कुर्वन्ति? जनाः कुर्वन्ति। किं कुर्वन्ति? स्नानं कुर्वन्ति। जनाः कुत्र स्नानं कुर्वन्ति? जनाः नद्याः स्नानं कुर्वन्ति। के प्रक्षालयन्ति? जनाः प्रक्षालयन्ति। जनाः कानि प्रक्षालयन्ति? जनाः वस्त्राणि प्रक्षालयन्ति। जनाः कुत्र वस्त्राणि प्रक्षालयन्ति? जनाः नदीजले वस्त्राणि प्रक्षालयन्ति। के निवर्तन्ते? जनाः निवर्तन्ते। जनाः किं कृत्वा निवर्तन्ते? जनाः विसृज्य निवर्तन्ते। जनाः किं विसृज्य निवर्तन्ते? जनाः मलमूत्रादिकं विसृज्य निवर्तन्ते। पुनः चञ्चलः वृक्षम् उपगम्य अपृच्छत्। चञ्चलः वृक्षस्य समीपं गत्वा पृष्टवान्। पुनः वृक्षम् इत्यत्र वृक्ष इति अकारान्त पुल्लिंग द्वितीया विभक्ति एकवचनम्। तडूम इत्यर्थः उपगम्य उपगम्यप्य। अपृच्छत् पृच्छ धातु लङ्लकार प्रथम पुरुष एकवचनम् अस्ति। क अपृच्छत्? चञ्चलः अपृच्छत्। चञ्चलः कम् अपृच्छत्? चञ्चलः वृक्षम् अपृच्छत्। हिंदी अर्थ। चंचल पेड़ के पास जाकर पूछता है। नदी जल जब उसे कहती है कि हाँ, ये सही है कि सभी स्वार्थी हैं, तब वह पुनः वृक्ष के पास जाकर पूछता है। वृक्ष अवदत्, मानवाः अस्माकं छायायां विरमन्ति, अस्माकं फलानि खादन्ति, पुनः कुठारे प्रहृत्य अस्मभ्यं सर्वदा कष्टं ददति। यत्र कुत्रापि छेदनं कुर्वन्ति, सर्वं स्वार्थं समीहते।
तो पेड़ भी यही कहता है कि मानवा मनुष्य अस्माकम हमारी छाया में विरमन्ति विश्राम करते हैं। अस्माकम फलानि खादन्ति हमारे फलों को खाते हैं। पुनः और फिर से कुठारे यानी कुल्हाड़ी से प्रहृत्य प्रहार करके अस्मभ्यम हम सभी को सर्वदा हमेशा कष्टम ददति कष्ट देते हैं। यत्र कुत्रापि छेदनम कुर्वन्ति और कहीं भी हमारे में छेद कर देते हैं, हमें कष्ट पहुंचा देते हैं, हमें घायल कर देते हैं। सर्वं स्वार्थम समीयते सभी स्वार्थी हैं। वृक्षा उक्तवान तात्पर्यमस्ति वृक्षा उक्तवान मानवा वृक्षाणां छायायां विश्रामं कुर्वन्ति वृक्षाणां फलानि खादन्ति तथापि परशुभिः सर्वदा वृक्षाणां छेदनं कुर्वन्ति अतः सर्वः स्वार्थे समीयते। सर्वजनाः स्वार्थी सन्ति ते केवलं स्वस्य विषये चिन्तयति। मानवः इत्यत्र मानव इति अकारान्त पुल्लिङ्ग प्रथमा विभक्ति बहुवचनम् इत्युक्ते मनुष्याः। अस्माकम् अस्मद् इति तकारान्त सर्वनाम शब्दः षष्ठी विभक्ति एकवचनं। छायायाम् इति अकारान्त स्त्रीलिङ्ग सप्तमी एकवचनं। विरमन्ति भी उपसर्ग रम धातु लट लकार प्रथम पुरुष बहुवचनमस्ति विश्रामं कुर्वन्ति। फलानि फल इति अकारान्त नपुंसकलिङ्ग शब्द प्रथमा विभक्ति बहुवचनमस्ति। खादन्ति खाद धातु लट लकार प्रथम पुरुष बहुवचनं खादनं कुर्वन्ति। कुठारे कुठार इति अकारान्त पुल्लिङ्ग शब्दः तृतीया विभक्ति बहुवचनं। परशुभे प्रहृत्य प्रउपसर्ग रे धातु लय प्रत्यय प्रहारं कृत्वा। सर्वदा इति कालबोधक अव्यय सदैव कष्टं कष्ट इति अकारान्त नपुंसकलिङ्ग शब्द द्वितीया विभक्ति एकवचनं। ददति इति अस्मिन् क्रियापदे दा धातु लट लकार प्रथम पुरुष बहुवचनं। कुत्रापि कुत्र प्लस अपि। भावार्थ क अवदत् वृक्षावदत्। के विरमन्ति मानवः विरमन्ति मानवः कुत्र विरमन्ति मानवः छायायां विरमन्ति मानवः केषां छायां विरमन्ति मानवः अस्माकं छायायां विरमन्ति। के ददति मानवः ददति मानवः किं ददति मानवः कष्टं ददति मानवः केभ्यः कष्टं ददति मानवः वृक्षेभ्यः कष्टं ददति मानवः कै बृहत्य कष्टं ददति मानवः कुठारै प्रहृत्य वृक्षेभ्यः कष्टं ददति मानवः किं कुर्वन्ति मानवः छेदनं कुर्वन्ति मानवः केषां छेदनं कुर्वन्ति मानवः वृक्षाणां छेदनं कुर्वन्ति मानवः कुत्र छेदनं कुर्वन्ति मानवः यत्र कुत्रापि छेदनं कुर्वन्ति। समीपे एका लोमशिखा बद्रीगुल्मानां पृष्ठे लीना एतां वार्तां शृणोति स्म। सा सहसा चञ्चलम् उपसृत्य का वार्ता माम् अपि विज्ञापय। हिंदी अर्थ समीप में ही एक लोमड़ी पेड़ के वृक्ष के पीछे छुपी हुई थी और ये बातें सुन रही थी। सा वह सहसा अचानक चंचलम उपसृत्य चंचल के पास जाकर पूछती है का वार्ता क्या बात है माम अपि विज्ञापय मुझे भी बताओ। तात्पर्यमस्ति तत्र पार्श्वे एव बद्रीगुल्मा नाम बद्रीपादप समूहस्य पृष्ठे निगूढा एका शृगाली एतां वार्तां शृण्वन्ती आसीत्। सा शृगाली अकस्मात् एव चञ्चलस्य समीपम् आगत्य वदति का वार्ता अस्ति भवान् मम कृते अपि बोधयतु। समीपे समीप इति अकारान्त पुल्लिङ्ग सप्तमी विभक्ति एकवचनम्। एका आकारान्त संख्यावाचक सर्वनाम स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनमस्ति। लोमशिखा इति अकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। बद्रीगुल्मानाम् इति अकारान्त षष्ठी एकवचनं। बद्रीपादप समूहानां पृष्ठे अकारान्त नपुंसकलिङ्ग सप्तमी विभक्ति एकवचनं। निलीना निगूढा शृणोति अस्मिन् क्रियापदे श्रु धातु लट् लकार प्रथम पुरुष एकवचनं। स्म भूतकाल भूतकम् अव्ययपदं सहसा अव्ययपदमस्ति। उपसृत्य उपसर्ग श्री धातु ल्यप् प्रत्ययः समीपम् आगत्य कथयति कथ लट् लकार प्रथम पुरुष एकवचन। विज्ञापय विज्ञा धातु निष् लोट लकार प्रथम मध्यम पुरुष एकवचनमस्ति। का शृणोति स्म एका लोमशिखा कां शृणोति स्म लोमशिखा वार्तां शृणोति स्म। लोमशिखा कुत्र निलीना बद्रीगुल्मानां पृष्ठे निलीना। गुल्मानां पदस्य कः अभिप्रायः गुल्मानां पदस्य अभिप्रायः अस्ति वृक्षसमूहानां। लोमशिखा चञ्चलम् उपसृत्य किं कथयति लोमशिखा चञ्चलम् उपसृत्य कथयति का वार्ता मामपि विज्ञापय। मामपि विज्ञापय इत्यस्मिन् वाक्ये विज्ञापय इति क्रियापदस्य कर्तृपदं त्वम् अर्थात् चञ्चल।
पुनः स अवदत् मातृ स्वसा अवसरे त्वं समागतवती मया अस्य व्याघ्रस्य प्राणः रक्षिता परम् एषः माम् एव खादितुम् इच्छति। चञ्चला कथयत् मातृ स्वसा त्वम् उचितसमये आगतवती अहम् अस्य व्याघ्रस्य प्राणान् रक्षितवान् परन्तु एषः अधुना माम् एव भोक्तुम् इच्छति। हिंदी अर्थ वह बोला, हे मौसी, तुम समय पर आई हो। मेरे द्वारा इस बाघ के प्राण की रक्षा की गई लेकिन यह मुझे ही खाना चाहता है। इति भाववाचक अव्ययपदमस्ति। मातृस्वसा मातृस्वस्त्री ऋकारान्त स्त्रीलिंग संबोधने प्रथमा विभक्ति एकवचनम्। अवसरे इत्यत्र अवसर इति अकारांत पुल्लिंग शब्द सप्तमी एकवचनम्। समागतवती इकारांत स्त्रीलिंग प्रथमा विभक्ति एकवचनम्। प्राण इति अकारांत पुल्लिंग प्रथमा विभक्ति बहुवचनम् अस्ति। रक्षिता इत्यत्र रक्षित धातु अकारांत पुल्लिंग प्रथमा विभक्ति एक बहुवचनम्। मामेव माम प्लस एव खादितुम् खाद्धातु तुम प्रत्यय। का समागतवती लोमशिका समागतवती। तदनन्तरं सः लोमशिकाय निखिलां कथां निवेदयत् पश्चात् चञ्चला शृगालैः संपूर्णं कथां श्रावितवान्। इसके बाद वह लोमड़ी को सारी कथा बता देता है। तदनन्तरम् इति अव्ययपदं तत्पश्चात् लोमशिकायै अकारान्त स्त्रीलिंग चतुर्थी विभक्ति एकवचनमस्ति। निखिलाम् आकारान्त स्त्रीलिंग द्वितीया विभक्ति एकवचनं। निवेदयत् उपसर्ग विदधातु लट् लकार प्रथम पुरुष एकवचनं। निवेदितवान् श्रावितवान्। कः निवेदयत् सः निवेदयत्। स इत्युक्ते चञ्चलः निवेदयत्। चञ्चला कां निवेदयत्। चञ्चला निखिलां कथां निवेदयत्। पुनः पश्यन्तु लोमशिका चञ्चलम् अकथयत् बाढं त्वं जालं प्रसार्य। पुनः सा व्याघ्रम् अवदत् केन प्रकारेण त्वम् एतस्मिन् जाले बद्धः इति अहं प्रत्यक्षं द्रष्टुम् इच्छामि। हिंदी अर्थ अस्ति लोमड़ी चंचल को कहती है, ठीक है तुम फिर से जाल फैलाओ। और फिर से वह बाघ को कहती है, तुम किस प्रकार इस जाल में थे, मैं इसे फिर से देखना चाहती हूँ। श्रृगाल तात्पर्यमस्ति। श्रृगाली अवदत् भवान् पुनः चञ्चलं जालं प्रसारय। चञ्चलं भवान् पुनः जालं प्रसारय। सा व्याघ्रम् उक्तवती पुनः त्वं जाले कथम् इत्यहं साक्षात् अवलोकयितुम् इच्छामि। अकथयत् अस्मिन् क्रियापदे कथ धातु लङ् लकार प्रथम पुरुष एकवचनमस्ति। बाढम् अव्ययपदमस्ति। प्रसारे प्रउपसर्ग स्त्री धातु निष्प्रत्यय लोट लकार प्रत्यय पुरुष एकवचनमस्ति। पुनः इति अव्ययपदं केन किम् इति मकारान्त सर्वनाम शब्द पुल्लिंग तृतीया विभक्ति एकवचनम् अस्ति। प्रकारेण इत्यत्र प्रकार इति अकारान्त पुल्लिंग शब्द तृतीया विभक्ति एकवचनम्। एतस्मिन् इत्यत्र एतद् इति दकारान्त सर्वनाम शब्द पुल्लिंग सप्तमी विभक्ति एकवचनम्। जाले इत्यत्र जाल इति अकारान्त नपुंसकलिंग शब्द सप्तमी विभक्ति एकवचनम्। बद्ध इत्यत्र बद्ध इति अकारान्त पुल्लिंग शब्द प्रथमा विभक्ति एकवचनम्। अवरुद्ध प्रत्यक्षं साक्षात् द्रष्टुं दृश् प्लस तुमुः। का कथयत् लोमशिका कथयत्। लोमशिका कम् अकथयत्। लोमशिका चञ्चलम् अकथयत्। लोमशिका चञ्चलं किम् अकथयत्। त्वं जालं पुनः प्रसारय इति लोमशिका चञ्चलम् अकथयत्। अस्मिन् वाक्ये त्वम् इति पदं कस्मै प्रयुक्तम्। अस्मिन् वाक्ये त्वम् इति पदं चञ्चलाय प्रयुक्तम्। लोमशिका चञ्चलाय किं प्रसारयितुं वदति। लोमशिका चञ्चलाय जालं प्रसारयितुं वदति। इच्छामि अर्थात् वाञ्छामि। का इच्छति। लोमशिका इच्छति। लोमशिका किमिच्छति। लोमशिका द्रष्टुमिच्छति। लोमशिका कथं द्रष्टुमिच्छति। लोमशिका प्रत्यक्षं द्रष्टुमिच्छति। लोमशिका किं प्रत्यक्षं द्रष्टुमिच्छति। व्याघ्रः केन प्रकारेण एतस्मिन् जाले बद्धः इति लोमशिका प्रत्यक्षं द्रष्टुम् इच्छति। बद्धः अर्थात् निबद्धः। कः बद्धः जातः। त्वं बद्धः जातः। अत्र त्वम् इति पदं कस्मै प्रयुक्तम्। अत्र त्वम् इति पदं व्याघ्राय प्रयुक्तं। व्याघ्रः कुत्र बद्धः जातः। व्याघ्रः जाले बद्धः जातः। व्याघ्रः तद्वृत्तान्तं प्रदर्शयितुं तस्मिन् जाले प्राविशत्। लोमशिका पुनः अकथयत् सम्प्रति पुनः पुनः कूर्दनं कृत्वा दर्शय। हिंदी अर्थ बाघ उस जाल में फिर से फंस गया, प्रवेश किया। लोमड़ी फिर से बोली, अब तुम बार बार कूद के दिखाओ। व्याघ्रः जाले कथं बद्धः इति क्रियां दर्शयितुं पुनः जालं प्रविष्टवान्। शृगाली व्याघ्रं पुनः उक्तवती, अधुना पुनः पुनः कूर्दनं कृत्वा मां दर्शय। वृत्तान्तं वृत्तान्त अकारान्त पुल्लिंग द्वितीया विभक्ति एकवचनं। प्रदर्शयितुं प्रउपसर्ग दृष् धातु तुमुन् प्रत्यय। प्राविशत् प्रउपसर्ग
विष धातु लंग लकार प्रथम पुरुष एकवचनम संप्रति अधुना कुर्दनम अकारांत नपुंसकलिंग विष इति धातु निष् प्रत्यय लोट लकार मध्यम पुरुष एकवचनम अस्ति। कः प्राविशत् व्याघ्रा प्राविशत् व्याघ्रा कुत्र प्राविशत् जाले व्याघ्रा किमर्थं जाले प्राविशत् वृत्तान्तं प्रदर्शयितुं। कः कथयत् लोमशिका कथयत् लोमशिका किम् अकथयत् सम्प्रति पुनः पुनः कूर्दनं कृत्वा दर्शय। स तथैव समाचरत् अनारतं कूर्दनेन सह श्रान्ताभवत्। बद्धः व्याघ्रः क्लान्ता सन् निस्सहायो भूत्वा तत्र अपतत्। प्राणभिक्षामिव च अयाचत। लोमशिका व्याघ्रम् अवदत् सत्यं त्वया भणितं सर्वं स्वार्थं समीहते। स व्याघ्रः तथा एव अकरोत् निरन्तरमुत्पन्नेन सह जाले बद्धः स चञ्चलान् सहायतया याचितवान्। तथैव तथा एव समाचरत्। समुपसर्ग षड्धातु लङ्लकार प्रथम पुरुष एकवचनम् अनारतं निरन्तरं कूर्दने नकारान्त पुल्लिंग तृतीया विभक्ति एकवचनम् श्रान्ता श्रान्तिति अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम् क्लान्ता क्लान्तिति अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम् निस्सहाया इत्युक्ते असहायः सन् नकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनमस्ति भूत्वा अपतत् अयाचत लङ्लकार प्रथम पुरुष एकवचनमस्ति क्रियापदम् अस्ति। व्याघ्रः कथं समाचरत् व्याघ्रः तथैव यथा लोमशिका कथयत् तथैव समाचरत्। निस्सहाया भूत्वा व्याघ्रः काम अयाचत निस्सहाया भूत्वा व्याघ्रः प्राण भिक्षामेव अयाचत। लोमशिका अवदत् सत्यं त्वया वर्णितं लोमशिका व्याघ्रं किम् अवदत् लोमशिका व्याघ्रम् अवदत् सत्यं त्वया वर्णितं सर्वं स्वार्थं समीहते। धन्यवादः।